श्रीराम जय जय राम, श्रीराम जय जय राम। नारायण समारंभां शंकराचार्य बंधुमां सदाचार्य पर्यन्तां वंदे गुरु परंपरां। श्री गुरुचरण सरोज रज निज मन मुकुर सुधारि वर्णो रघुबर विमल जसु जोदायक फलुचार। ओम श्री सीतारामचंद्राभ्यां नमः उमामहेश्वराभ्यां नमः श्री एकादशी दक्षिणेश्वर धाम तरकाशीनुते नमः। ओम श्री परमात्मने नमः। ओम श्रीमद्भगवद्गीता अथ चतुर्थोऽध्यायः। श्री भगवानुवाच इमं विवस्वते योगं प्रोक्तवानहमव्ययं विवस्वान्मनवे प्राह मनुरिक्ष्वा कवे ब्रवीत्। एवं परंपरा प्राप्तो मिमं राजर्षयो विदुः सकालीनेह महता योगो नष्टा परन्तपो सवेवायं मया ते अद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं एतदमुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयां स्वपास्वमालो प्रोक्तवानिति। श्री भगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप। अजोऽपि सन्नव्यत्यात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृताम् धर्म संस्थापनार्थाय संभवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं मे यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वीतराग भय क्रोधा मन्मया मामुपासिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम्। मम वर्तन्ते मनुष्या पार्थ सर्वशः कांक्षतः कर्मणां सिद्धिं यजन्ते इव देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यं मया सृष्टं गुणकर्म विभागशः। तस्य कर्तारमपि मां विद्य कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न च मे कर्मफले स्पृहा इति मां यो अभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं किं कर्म किम अकर्मेति कवयो अप्यत्र मोहिताः। तत्ते कर्म प्रवक्ष्यामि वज्ञात्वा मोक्षसे शुभात्। कर्मणो ह्यपि बोध्यव्यं च विकर्मणः अकर्मणस्य बोध्यव्यं गहना कर्मणो गतिः। कर्मण्यकर्म यः पश्येत् कर्माणि च कर्मया स बुद्धिमान् मनुष्येषु यशयुक्तः कृष्णकर्मकृत्। यस्य सर्वे समारंभा कामसंकल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पंडितं बुधाः। त्यक्त्वा कर्मफलासंगं नित्यतृप्तो निराशयः कर्मण्यभिप्रवृत्तोऽपि नैव किंचित् करोति सः। निराशीर्यच्चित्तात्मा त्यक्त सर्वपरिग्रहः शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्। यदीक्षालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः समासिद्धावसिद्धौ च कृत्वापि न निबध्यते। गतसंगस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरितः कर्मं समग्रं प्रविलीयते। ब्रह्मार्पणं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना। दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावापरे यज्ञं यज्ञेनैवापजुह्यति। श्रोत्रादीनिन्द्रियैर्ण्यन्मन्ये संयमाग्निषु जुह्वति शब्दादीन् विषयानन्य इन्द्रियाग्निषु जुह्वति। सर्वाण्येन्द्रियकर्माणि प्राणकर्माणि चापरे
आत्मसंयम योगाग्नो जुह्वति ज्ञान दीपिते द्रव्य यज्ञा तथा तपो यज्ञा योग यज्ञा तथा परे स्वाध्याय ज्ञान यज्ञाश्च यतयः संसिद्व्रताः अपाने जुह्वति प्राणं प्राणे अपानं तथा परे प्राणापानगतो रुद्ध्वा प्राणायाम परायणाः अपरे नीताहाराः प्राणान् प्राणेषु जुह्वति सर्वे अप्येते यज्ञविदो यज्ञक्षपितकल्मषाः यज्ञशिष्टा मृतभुजो यान्ति ब्रह्म सनातनम् नायं लोको अस्त्यज्ञस्य कुतो अन्यः कुसत्तमः एवं बहुविधा यज्ञा वित्ता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्ये मयाद्यज्ञान् ज्ञानयज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डव येन भूतान् शेषेण द्रव्य द्रक्ष्यात्मन्यथोऽपि मयि अपि चेदपि पापेभ्यो सर्वेभ्यः प्रापकृत्तमः सर्वं ज्ञानप्ललेनैव वृजिनं सन्तरिष्यसि यथैधांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परा संयतेन्द्रियः ज्ञानं लब्धा परा शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धानस्य संशयात्मा विनश्यति नयं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणं ज्ञानसंच्छिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मान् ज्ञानसम्भूतं हृत्स्थं ज्ञानासीनात्मनः चित्वैनं संशयं योगो मातिष्ठोत्तिष्ठ भारत। ओम तत्सदि श्रीमद्भगवद्गीतासु निखत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञान कर्म संन्यास योगो नाम चतुर्थोऽध्यायः। श्रीराम जय राम, जय जय राम, श्रीराम जय राम।